स्वरूपाय श्री सीतारामचन्द्रस्वामिदेवताभ्यो नमः। ओं गणानां तपा गणपतिगं हवामहे कविं कवीनामुष्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिश्चेदसादनो श्रीमन्महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयभिर्वाजनीवति श्रीमहासरस्वते नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओं। मा उपात्त दुर्दक्षेद्वार श्री परमेश्वरः श्री परमेश्वरामृत श्री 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 परमेश्वरा प्रीत्यर्थं शुभांश शुभे श्रवणमुहूर्त श्री महारुष्णाज्ञाया प्रवर्तमानस्य अद्य ब्राह्मणः द्वितीय प्रार्धे श्वेतवरः कल्पेः वैवस्वता अमनन्तरकलियुगे प्रथमपादे जम्बुद्वीपे भरतवर्षे भरतखण्डे मेर्वो दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रान्तस्य कृष्णागोदावरी ओर्मध्यप्रदेशस्य श्रीमते नारायणस्य देवता आलय प्राङ्गण सन्निधौ अस्मिन् वर्तमानं हारिका चन्द्रमाने षष्ठी संवत्सरे ब्रह्म संवत्सरे श्री क्रोधी नाम संवत्सरं दक्षिणायनं ग्रीष्मऋतुं याम् आषाढमासं बहुलपक्षम् एकादशतिथोः सौम्यवासरः शुभवासरः रोहिणी नक्षत्रयुक्तः शुभयोगे शुभकरणे एवं गुणाविशिष्टायां शुभतो श्रीमानस्य गोत्रोद्भवाय वशिष्ठगोत्रोद्भवस्य श्रीमते नारायणस्य नामदेवस्य नानाविध परिमलपत्रपुष्पभोजपुष्पालङ्कारपुष्पाक्षत यथाशक्ति सौम्यवासरः प्रातःकालर्चनापूजां करिष्ये। श्रीमानस्य गोत्रोद्भवाय उपर्लगोत्रोद्भवस्य गंगवर परमेश बाबू नाम देवस्य धर्मपत्नी समेतस्य रमा नाम देवस्य सहपुत्रिका पुत्रस्य अशोक बाबू नाम देवस्य जननी नाम देवस्य अस्माकं सहकुटुम्बानां सहबान्धवानां सह बन्धुबान्धव्यानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधा फलापुरुषार्थसिद्ध्यर्थं धन कनक वाहन वस्तु सिद्ध्यर्थं मम जातकस्य समस्त ग्रहदोष पीडपरिहार निवारणा सिद्ध्यर्थं मम जातकस्य समस्त शनिदोष पीडपरिहार निवारणा सिद्ध्यर्थं मम जातकस्य समस्त सूर्यादीनां नवानां ग्रहाणां ये ग्रहाणाम् अर्चन्त अनुकूलता फलसिद्ध्यर्थं गृह अखण्डलक्ष्मी दिनदिन अभिवृद्ध्यर्थं गुहा स्त्रीलक्ष्मी योग्यता अर्चन्त अनुकूलता फलसिद्ध्यर्थं लक्ष्मी निवास गृह सन्निधान व्यापाररीत्या व्यवसायरीत्या वृत्तिरीत्या उद्योगरीत्या अर्चन्त अनुकूलता फलसिद्ध्यर्थं श्रीमते नारायणस्य श्री सीतारामलक्ष्मणा समेत भक्ताञ्जनेय स्वामी देवता प्रीत्यर्थं श्रीमते नारायणस्य श्री सीतारामलक्ष्मणा समेत भक्ताञ्जनेय स्वामी वृद्धश्री नानाविध परिमलपत्र पुष्पभोज पुष्पालङ्कार पुष्पाक्षर यथाशक्ति सौम्यवासरः सीतारामलक्ष्मण समेत भक्ताञ्जनेय स्वामी देवता अर्चना पूजां करिष्ये।